ओम श्री महागणाधिपतिभ्यो नमः। ओम शुक्लांबरधरं विष्णुं च सुवर्णं चतुर्भुजं प्रसन्नवदनं ध्याये सर्वविघ्नोपशान्तये अगजानपद्माकरं गजाननमानसमनेकदन्तं भक्तानां एकदन्तमुपास्मते। ओम श्री महागणाधिपतिभ्यो नमः। ओम गणेशाय नमः। पादं पूजयामि। ओम एकदन्ताय नमः। गुल्पं पूजयामि। ओम शूर्पकर्णाय नमः। जानिनी पूजयामि। ओम विघ्नराजाय नमः। जञ्जं पूजयामि। ओम शिखवाहनाय नमः। ऊरुं पूजयामि। ओम अरम्बराय नमः। कंठिं पूजयामि। ओम लंबोदराय नमः। उदरं पूजयामि। ओम गणनाथाय नमः। नाभिं पूजयामि। ओम गणेशाय नमः। हृदयान् पूजयामि। ओम कंबकण्ठाय नमः। कंठं पूजयामि। ओम स्कंदगजनाय नमः। स्कंदं पूजयामि। ओम पाशहस्ताय नमः। हस्तान् पूजयामि। ओम गजवक्त्राय नमः। वक्त्रं पूजयामि। ओम विघ्नान्त्रे।